न कर्मणामम्भा नैष्कर्म्यम् पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिम् समधिगच्छति न कर्मणाम् अनारम्भात् नैष्कर्म्यम् पुरुषः अश्नुते न च सन्न्यसनात् एव सिद्धिं समाधिगच्छति न कर्मणा मनारम्भात् न कर्मणा मनारम्भात् नैष्कर्म्यं पुरोषोऽश्नुते नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव न च सन्न्यसनादेव सिद्धिम् समधिगच्छति सिद्धिम् समधिगच्छति न कर्मणामनारम्भान्ैष्कर्म्यम् पुरुषोऽश्नुते

न च सन्न्यसनादेवसिद्धिम् समधिगच्छति न कर्मणा मनारम्भैष्कर्म्यम् पुरुषोश्नुते न च सन्न्यसनादेव समधिगच्छति